हरि ओम आशुशिशानो रेखभो न भीमो घनाघनाः शोभनस्य रेखणीनां संक्रन्दनो निमिख एकवीराः शतगुंसेना अजयत्साकमिन्द्राः संक्रन्दनेन निमिखेन जिष्णुना व्युत्कारेण दुश्चवनेन धृष्णुना तदिन्द्रेण जयत तत्सहधवञ्जुधो नर इखुहस्तेन वृष्णा स इखुहस्तैः सनिखङ्गिभिर्वशी सग्गु सृष्टा सयुध इन्द्रो गणेन सग्गु सृष्टजित्सोमपाबाहु शर्द्युग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारथेन रक्षो हामित्राम् अपबाधमानाः प्रभञ्जन्सेनाः प्रमृणो युधा जयन्नस्मा कमेध्यवितारथानाम् बलविज्ञायस्थवीराः प्रवीराः सहस्वान्वाजी सहमान उग्राः अभिवीरो अभिसत्वासहो याजैत्रभिन्द्ररथमा तिष्ठ गोवित गोत्रभिदङ्गोविदं वज्रबाहुन् जयन्तमजमप्रमृणन्तमोजसा इमग्गुंसजाता अनुवीरयध्वमिन्द्रग्गुं सखायो अनुसग्गुं रभध्वम् अभिगोत्राणि सहसा गाहमानोदयो वीराः शतमन्युरिन्द्राः दुश्चवनाः प्रेतना खाडयुध्योऽस्माकग्गु सेना अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञाः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो यन्त्रग्रम् इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुताग्मुशर्ध्व पुरम् महामनसां भुवनच्चवानां भोखो देवानां जयता मुदस्सात् उद्धरेखयमघवन्ना युधान्यसत्त्वनां मामकानां मनाग्मुषि उद्रत्रहन् वाजिनान्युद्रथानां जयतां जन्तुघोखाः अस्माकमिन्द्राः समृते खुद्वजे खुस्माकञ्जा इखवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मा उदेवा अवताहवेखु अमीखाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यप्वे परेहि अभिप्रेहि निर्दहरसुशोकैरन्धेन मित्रास्तमसा सचन्ताम् अवसृष्टा परापतो शरव्ये ब्रह्मसद्गुंशिते गच्छामित्रान् प्रपद्यस्व मामीखं कैचनोच्छिखा प्रेताजयता नर इन्द्रो वः शर्म यच्छतु उरावः सन्तु बाहवो न धिक्ष्या यथा सथ
असौजासेन मरुतः परेखामभ्यैति न ओजसा स्पर्धमाना ताङ्गुहत तमसा पव्रतेन यथामि अन्यो अन्यन्न जानन् यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म यच्छतु विश्वाः शर्म यच्छतु मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजा प्रेतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते रेणोतु जयन्तन्त्वानुदेवामदन्तु ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो शिवो नामासि स्वधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखेन्नाद्य यप्रजननायरा यस्पोखाय सुप्रजास्त्वाय सुवीर्याय विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रन्तन्न आसुव द्यौः शान्तिरन्तरिक्षगु शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो जतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः ॐ शान्तिः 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 सुशान्तिर्भवतु लक्ष्मीकान्तेश्वर महादेव की जय। संजू